सभी भक्तों को जय श्री राम। आज आप दिव्य मारुति कवच पूरे 5 बार श्रवण करने वाले हैं। मारुति कवच एक शक्तिशाली कवच है। इस कवच को यदि कोई व्यक्ति नित्य पाठ करता है या श्रवण करता है तो उसके जीवन से समस्त प्रकार के संकट, विघ्न, विपत्ति हमेशा के लिए दूर हो जाते हैं। भूत प्रेत, तंत्र व्याधि, रोग व्याधि और शत्रु बाधा समाप्त हो जाती है। इस कराल काल कलयुग में सिर्फ हनुमान जी मारुति नंदन ही हैं जो हर तरह के कष्ट से मुक्ति देंगे और कृपा करेंगे। चलिए हनुमान जी का ध्यान करें और कवच का पूरा श्रवण करें। हमारे वीडियो यदि आपको अच्छे लगते हैं तो चैनल सब्सक्राइब करें, वीडियो लाइक करें और कमेंट में जय श्री राम लिखें। हनुमान जी की कृपा जल्द ही प्राप्त होगी। जय श्री राम। श्री मारुति कवचम सनत्कुमार उवाच कार्तवीर्यस्य कवचम कथितं ते मुनीश्वर मोह विध्वंसनं जैत्रं मारुते कवचम शृणु यस्य संधारणा सद्यः सर्वे नश्यन्ति उपद्रवः भूत प्रेतारिजं दुःखं नाशमेति न संशयः एकदाहं गतो द्रष्टुं रामं रमयताम्बरम् आनन्दवनिका संस्थं ध्यायन्तं स्वात्मनः पदं तत्र रामं रमानाथं पूजितं त्रिदशेश्वरैः नमस्कृत्य तदाधिष्ठासनं स्थितवान् पुरः तत्र सर्वे तया व्रतं रावणस्य वधान्तकं पृष्टं प्रोवाच राजेन्द्रः श्रीरामः स्वयमादराः कथान्ते भगवान् मारुते कवचं ददौ तमहं ते प्रवक्ष्यामि न प्रकाश्यं कुत्रचित् भविष्यदेतन्निर्दिष्टं बालभावेन नारद श्रीरामेणाञ्जनासूनो भुक्तिमुक्ति प्रदायकं कवच हनुमान् पूर्वतः पातु दक्षिणे पवनात्मजः पातु प्रतीच्यामक्षक्तः सौम्ये सागरतारकम् ऊर्ध्वं पातु कपिश्रेष्ठः केसरी प्रियनन्दनः अधस्ताद् विष्णुभक्तस्तु पातु मध्ये च पावनिः लङ्काभिदाहकः पातु सर्वपदभ्यो निरन्तरं सुग्रीव सचिवः पातु मस्तकं वायुनन्दनः बालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरं नेत्रे छायापहारी च पातु नः प्लवगेश्वरः कपोलौ कर्णमूले च पातु श्रीरामकिङ्करः नासाग्रमञ्जनासूनु पातु वक्त्रं हरीश्वरः पातु कण्ठं तु दैत्यारिः स्कन्धौ पातु सुरारिजत भुजौ पातु महातेजा करौ चाचरणायुधः नखान्नखायुधः पातु उच्छौ पातु कपीश्वरः वक्षो मुद्रापहारी च पातु पार्श्वे भुजायुधः लङ्कानीभूर्जनः पातु पृष्ठदेशे निरन्तराभि श्रीराम भक्तस्तु कटिं पातु नीलात्मजः गुह्यं पातु महाप्राज्ञः शक्तनी अतिथिप्रियः ऊरू च जानुनी पातु लङ्का प्रासादभञ्जनः जघ्रे पातु कपिश्रेष्ठो गुल्फौ पातु महाबलः अचलोद्धारकः पातु पादौ भास्करसन्निभः अङ्गानि पातु सत्त्वाढ्यः पातु पादाङ्गुलीः सदा मुखाङ्गानि महासूरः पातु रोमाणि चात्मवान् दिवारात्रौ त्रिलोकेषु सदा गतिसुतो वतु हितं व्रजन्तमासीनं पिबन्तं भक्षतं कपिः लोकोत्तरगुणः श्रीमान् पातु त्र्यम्बकसम्भवः प्रमत्तमप्
प्रमत्तम्ब शयानं गहनेऽम्बुनिः स्थलेऽन्तरिक्षे हाग्नौ वा पर्वते सागरे द्रुमे संग्रामे संकटे घोरे विराट रूप धरो बतु डाकनी साकनी मारी काल रात्रि मरीचिका शयानं मां विभूपातु पिशाचोरगराक्षसी दिव्यदेहधरो श्रीमान् सर्वसत्त्वभयङ्करः साधकेन्द्रावनः सस्व पातु सर्वत्र एव मां यद्रूपं भीषणं दृष्ट्वा पलायन्ते भयानकाः स सर्वरूपः सर्वज्ञः सृष्टिस्थितिकरोऽवतु स्वयं ब्रह्मा स्वयं विष्णुः साक्षाद्देवो महेश्वरः सूर्यमण्डलगः श्रीदः पातु कालत्रयेऽपि मां यस्य शब्दमुपाकरण दैत्यदानवराक्षसाः देवा मनुष्यास्तिर्यश्च स्थावरा जङ्गमास्तथा सभया भयनिर्मुक्ता भवन्ति स्वकृतानुगाः यस्यानेक कथा पुण्यः श्रूयन्ते प्रतिकल्पके सोवतात् साधकश्रेष्ठं सदा रामपरायणः वैधातृ प्रभृति यत्किञ्चित् दृश्यतेत्यलं विद्धि व्याप्तं यथा कीसरूपेणाञ्जनेन तत् यो विभूषोऽहमेषोऽहं स्वयः स्वयमणुर्बृहद्यजुःसामरूपश्च प्रणवस्त्रीवृतध्वरः तस्मै स्वस्मै च सर्वस्मै नतोऽस्म्यात्मसमाधिना अनेकानन्तब्रह्माण्ड धृते ब्रह्मस्वरूपिणे समारजात्मने तस्मै नतोऽस्यात्मा स्वरूपिणे नमो हनुमते तस्मै नमो मारुतसूनवे नमः श्रीराम भक्ताय श्यामाय महते नमः नमो वानरवीराय सुग्रीव शख्यकारिणे लङ्काविदहनायाथ महासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तनिदानाय नमः सर्वोत्तरात्मने मेघनाद मखध्वंस कारणाय नमो नमः अशोकवनविध्वंस कारिणे जयदायिने वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेत्रे लङ्का प्रासादभञ्जिने ज्वलत्काञ्चनवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रजयदात्रे च रामदूताय ते नमः अच्छस्य वधकर्त्रे च ब्रह्मशस्त्रनिवारिणे लक्ष्मणाङ्गमहाशक्ति जातक्षतविनाशिनं रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय नमो नमः ऋक्षवानरवीरौघ प्रसादाय नमो नमः परसैन्यबलाघ्नाय शस्त्रास्त्रघ्नाय ते नमः विषघ्नाय दुषघ्नाय भयघ्नाय नमो नमः महारिपुभयघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राण यन्त्राणां स्तम्भकारिणे पयः पाषाणतरण कारणाय नमो नमः बालार्कमण्डलग्रासकारिणे दुःखहारिणे नखायुधाय भीमाय दन्तायुधधराय च विहङ्गमाय शरवाय वज्रदेहाय ते नमः प्रतिग्रामस्थितायाथ भूतप्रेतवधार्थिने करस्थशैलशस्त्राय रामशस्त्राय ते नमः कौपीन
हि न वाससे तुभ्यं राम भक्तिरताय च दक्षिणा सा भास्कराय सतां चन्द्रोदयात्मने कृत्या क्षतव्यथाग्नाय शर्वक्लेशहराय च स्वाम्याज्ञापार्थ संग्राम सख्य संजयकारिणे भक्तानां दिव्यवादेषु संग्रामे जयकारिणे किल्किलावबुबुकाराय घोरशब्दकराय च सर्वाग्निव्याधि संस्तब्धकारिणे भयहारिणे सदा वनफलाहार संतृप्ताय विशेषतः महान् बसिलाबद्ध सेतुबन्धाय ते नमः इत्येतत्कथितं विप्र मारुतेः कवचं शिवं यस्मै कस्मै न दातव्यं रक्षणीयं प्रयत्नतः अष्टगन्धैर्विलिख्याथ कवचं धारयेत्तु यः कण्ठे वा दक्षिणे बाहौ जयस्तस्य पदे पदे किं पुनर्बहुनोक्तेन साधितलक्षदमादरात् प्रजप्तमे तत्कवच असाध्यं चापि साधये ॐ श्रीनारद पुराणोक्तं मारुति कवचं सम्पूर्णम् ॐ हनु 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 हनुमते नमः मारुति नन्दनाय नमः ॐ श्रीमारुति कवचं सनत्कुमार उवाच कार्तवीर्यस्य कवचं कथितं ते मुनीश्वर मोहविध्वंसनं जैत्रं मारुते कवचं शृणु यस्य सन्धारणात् सद्यः सर्वे नश्यन्ति उपद्रवः भूतप्रेतारिजं दुःखं नाशमेति न संशयः एकदाहं गतो द्रष्टुं रामं रमयताम्बरम् आनन्दवनिका संस्थं ध्यायन्तं स्वात्मनः पदं तत्र रामं रमानाथं पूजितं त्रिदशेश्वरैः नमस्कृत्य तदाधिष्ठासनं स्थितवान् पुरः तत्र सर्वे तया भृत्यं रावणस्य वधान्तकं पृष्टं प्रोवाच राजेन्द्रः श्रीरामः स्वयमादरात् कथान्ते भगवान् मारुते कवचं ददौ तमहं ते प्रवक्ष्यामि न प्रकाश्यं कुत्रचित् भविष्यदेतन्निर्दिष्टं बालभावेन नारद श्रीरामेणाञ्जनासूनो भुक्तिमुक्तिप्रदायकं कवच हनुमान् पूर्वतः पातु दक्षिणे पवनात्मजः पातु प्रतीच्यामक्षक्तः सौम्ये सागरतारकम् ऊर्ध्वं पातु कपिश्रेष्ठः केशरी प्रियनन्दनः अधस्ताद् विष्णुभक्तस्तु पातु मध्ये च पावनिः लङ्काभिदाहकः पातु सर्वपदभ्यो निरन्तरं सुग्रीव सचिवः पातु मस्तकं वायुनन्दनः बालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरं नेत्रे छायापहारी च पातु नः प्लवगेश्वरः कपोलौ कर्णमूले च पातु श्रीराम किङ्करः नासाग्रमञ्जनासूनुः पातु वक्त्रं हरीश्वरः पातु कण्ठं तु दैत्यारिः स्कन्धौ पातु सुरारिजत भुजौ पातु महातेजा करौ चाचरणायुधः नखायुधः पातु उच्छौ पातु कपीश्वरः वक्षो मुद्रापहारी च पातु पार्श्वे भुजायुधः लङ्कानि भूर्जनः पातु पृष्ठदेशे निरन्तराभि श्रीराम भक्तस्तु कटिं पातु नीलात्मजः गुह्यं पातु महाप्राज्ञः शक्तनी अतिथिप्रियः
ऊरू च जानुनी पातु लंका प्रासाद भंजन जग्घे पातु कपिश्रेष्ठो गुलफौ पातु महाबलः अचलोद्धारकः पातु पादौ भास्कर सन्निभ्यः अंगानि पातु सत्त्वाढ्यः पातु पादांगुलीः सदा मुखांगानि महासूरः पातु रोमाणि चात्मवान् दिवारात्रौ त्रिलोकेषु सदा गतिसुतो बतु स्थितं व्रजन्तमासीनं पिबन्तं भक्षतं कपिः लोकोत्तरगुणः श्रीमान् पातु त्र्यम्बकसम्भवः प्रमत्तमप्रमत्तं शयानं गहनेऽम्बुनिः स्थलेऽन्तरिक्षेहाग्नौ पर्वते सागरे द्रुमे संग्रामे संकटे घोरे विराट रूप धरो बतु डाकनी साकनी मारी कालरात्रि मरीचिका शयानं मां विभूपातु पिशाचोरगराक्षसी दिव्यदेहधरो श्रीमान् सर्वसत्त्वभयङ्करः साधकेन्द्रावनः सस्वत् पातु सर्वत्र एव मां यद्रूपं भीषणं दृष्ट्वा पलायन्ते भयानकाः स सर्वरूपः सर्वज्ञः सृष्टिस्थितिकरो बतु स्वयं ब्रह्मा स्वयं विष्णु साक्षात् देवो महेश्वरः सूर्यमण्डलगः श्रीदः पातु कालत्रयेऽपि मां यस्य शब्दमुपाकरण दैत्यदानवराक्षसाः देवा मनुष्यास्तिर्यश्च स्थावरा जङ्गमास्तथा सभया भयनिर्मुक्ता भवन्ति स्वकृतानुगाः यस्यानेककथा पुण्यः श्रूयन्ते प्रतिकल्पके सोवताः साधकश्रेष्ठं सदा रामपरायणः वैधातृधातृप्रभृति यत्किञ्चित् दृश्यतेत्यलं विद्धि व्याप्तं यथा कीसरूपेणाञ्जनेन तत् यो विभूषो हमेशोऽहं स्वयः स्वयमणुर्बृहद्यजुःसामरूपश्च प्रणवस्त्रीवृतध्वरः तस्मै स्वस्मै च सर्वस्मै नतोऽस्म्यात्मसमाधिना अनेकानन्तब्रह्माण्ड धृते ब्रह्मस्वरूपिणे समारजात्मने तस्मै नतोऽस्यात्मा स्वरूपिणे नमो हनुमते तस्मै नमो मारुतसूनवे नमः श्रीराम भक्ताय श्यामाय महते नमः नमो वानरवीराय सुग्रीव शख्यकारिणे लङ्काविदहनायाथ महासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तनिदानाय नमः सर्वोत्तरात्मने मेघनाद मखध्वंसकारणाय नमो नमः अशोकवनविध्वंसकारिणे जयदायिने वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरक्षेत्रे लंका प्रासाद भंजिने ज्वलत्काञ्चनवर्णाय दीर्घलाङ्गूलधारिणे सौमित्र जयदात्रे च रामदूताय ते नमः अच्छस्य वधकात्रे च ब्रह्मशस्त्रनिवारिणे लक्ष्मणाङ्गमहाशक्ति जातक्षतविनाशिनं रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय नमो नमः ऋक्षवानरवीरौघ प्रसादाय नमो नमः परसैन्यबलाघ्नाय शस्त्रास्त्रघ्नाय ते नमः विषघ्नाय दुषघ्नाय भयघ्नाय नमो नमः महारिपुभयघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे
कारिणे पयः पाषाण तरण कारणाय नमो नमः बालार्कमण्डलग्रास कारिणे दुःखहारिणे नखायुधाय भीमाय दन्तायुधधराय च विहङ्गमाय शरवाय वज्रदेहाय ते नमः प्रतिग्रामस्थितायाथ भूतप्रेतवधार्थिने करस्थशैलशस्त्राय रामशस्त्राय ते नमः कौपीनवाससे तुभ्यं रामभक्तिरताय च दक्षिणासाभास्कराय सतां चन्द्रोदयात्मने कृत्याक्षतव्यथाग्नाय शरवक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम सख्यसञ्जयकारिणे भक्तानां दिव्यवादेषु सङ्ग्रामे जयकारिणे किल्किलावबुबुकाराय घोरशब्दकराय च सर्वाग्निव्याधिसंस्तब्धकारिणे भयहारिणे सदा वनफलाहार सन्तृप्ताय विशेषतः महान् बसिलाबद्ध सेतुबन्धाय ते नमः इत्येतत्कथितं विप्र मारुते कवचं शिवं यस्मै कस्मै न दातव्यं रक्षणीयं प्रयत्नतः अष्टगन्धैर्विलिख्याथ कवचं धारयेत्तु यः कण्ठे वा दक्षिणे बाहौ जयस्तस्य पदे पदे किं पुनर्बहुनोक्तेन साधितलक्षदमादरात् प्रजप्तमे तत्कवच असाध्यं चापि साधये ॐ श्रीनारदपुराणोक्तं मारुति कवचं सम्पूर्णम् ॐ हनु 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 हनुमते नमः मारुतिनन्दनाय नमः ॐ श्रीमारुति कवचं सनत्कुमार उवाच कार्तवीर्यस्य कवचं कथितं ते मुनीश्वर मोहविध्वंसनं जैत्रं मारुते कवचं शृणु यस्य सन्धारणा सद्यः शरवे नश्यन्ति उपद्रवः भूतप्रेतारिजं दुःखं नाशमेति न संशयः एकदाहं गतो द्रष्टुं रामं रमयतां वरम् आनन्दवनिका संस्थं ध्यायन्तं स्वात्मनः पदं तत्र रामं रमानाथं पूजितं त्रिदशेश्वरैः नमस्कृत्य तदाधिष्ठासनं स्थितवान् पुरः तत्र सर्वे तया भृत्यं रावणस्य वधान्तकं पृष्टं प्रोवाच राजेन्द्रः श्रीरामः स्वयमादरात् कथान्ते भगवान् मारुते कवचं ददौ तमहं ते प्रवक्ष्यामि न प्रकाश्यं कुत्रचित् भविष्यदेतन्निर्दिष्टं बालभावेन नारद श्रीरामेणाञ्जनासूनो भुक्तिमुक्तिप्रदायकं कवच हनुमान् पूर्वतः पातु दक्षिणे पवनात्मजः पातु प्रतीच्यामक्षक्तः सौम्ये सागरतारकम् ऊर्ध्वं पातु कपिश्रेष्ठः केशरी प्रियनन्दनः अधस्ताद् विष्णुभक्तस्तु पातु मध्ये च पावनिः लङ्काभिदाहकः पातु सर्वपदभ्यो निरन्तरं सुग्रीव सचिवः पातु मस्तकं वायुनन्दनः बालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरं नेत्रे छायापहारी च पातु नः प्लवगेश्वरः कपोलौ कर्णमूले च पातु श्रीराम
मे किङ्करः नासाग्रमञ्जनासूनुः पातु वक्त्रं हरीश्वरः पातु कण्ठं तु दैत्यारिः स्कन्धौ पातु सुरारिजता भुजौ पातु महातेजा करौ चाचरणायुधः नखायुधः पातु उच्छौ पातु कपीश्वरः वक्षो मुद्रापहारी च पातु पार्श्वे भुजायुधः लङ्कानि भूर्जनः पातु पृष्ठदेशे निरन्तराभि श्रीराम भक्तस्तु कटिं पातु नीलात्मजः गुह्यं पातु महाप्राज्ञः शक्तनी अतिथिप्रियः ऊरू च जानुनी पातु लङ्का प्रासादभञ्जनः जघ्रे पातु कपिश्रेष्ठो गुल्फौ पातु महाबलः अचलोद्धारकः पातु पादौ भास्करसन्निभः अङ्गानि पातु सत्त्वाढ्यः पातु पादाङ्गुलीः सदा मुखाङ्गानि महासूरः पातु रोमाणि चात्मवान् दिवारात्रौ त्रिलोकेषु सदा गतिसुतो वतु स्थितं व्रजन्तमासीनं पिबन्तं भक्षतं कपिः लोकोत्तरगुणः श्रीमान् पातु त्र्यम्बकसम्भवः प्रमत्तमप्रमत्तं शयानं गहनेऽम्बुनिः स्थलेऽन्तरिक्षे हाग्नौ पर्वते सागरे द्रुमे सङ्ग्रामे सङ्कटे घोरे विराट रूप धरो बतु डाकनी साकनी मारी कालरात्रि मरीचिका शयानं मां विभूपातु पिशाचोरगराक्षसी दिव्यदेहधरो श्रीमान् सर्वसत्त्वभयङ्करः साधकेन्द्रावनः सस्वत् पातु सर्वत्र एव मां यद्रूपं भीषणं दृष्ट्वा पलायन्ते भयानकाः स सर्वरूपः सर्वज्ञः सृष्टिस्थितकरो वतु स्वयं ब्रह्मा स्वयं विष्णुः साक्षाद्देवो महेश्वरः सूर्यमण्डलगः श्रीदः पातु कालत्रयेऽपि मां यस्य शब्दमुपाकरण दैत्यदानवराक्षसाः देवा मनुष्यास्तिर्यश्च स्थावरा जङ्गमास्तथा सभया भयनिर्मुक्ता भवन्ति स्वकृतानुगाः यस्यानेककथा पुण्यः श्रूयन्ते प्रतिकल्पके सोवताः साधकश्रेष्ठं सदा रामपरायणः वैधातृधातृप्रभृति यत्किञ्चित् दृश्यतेत्यलं विद्धि व्याप्तं यथा कीसरूपेणाञ्जनेन तत् यो विभूषोऽहमेषोऽहं स्वयः स्वयमणुर्बृहद्यजुःसामरूपश्च प्रणवस्त्रीवृतध्वरः तस्मै स्वस्मै च सर्वस्मै नतोऽस्म्यात्मसमाधिना अनेकानन्तब्रह्माण्ड धृते ब्रह्मस्वरूपिणे समारजात्मने तस्मै नतोऽस्यात्मा स्वरूपिणे नमो हनुमते तस्मै नमो मारुतसूनवे नमः श्रीराम भक्ताय श्यामाय महते नमः नमो वानरवीराय सुग्रीव शख्यकारिणे लङ्काविदहनायाथ महासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तनिदानाय नमः सर्वोत्तरात्मने मेघनाद मखध्वंसकारणाय नमो नमः अशोकवनविध्वंसकारिणे जयदायिने वायुपुत्र
पुत्राय वीराय आकाशोदरगामिने वनपालशिरच्छेत्रे लंका प्रासाद भंजिने ज्वलत्कांचन वर्णाय दीर्घलांगूलधारिणे सौमित्र जयदात्रे च रामदूताय ते नमः अच्छस्य वधकात्रे च ब्रह्मशस्त्र निवारिणे लक्ष्मणांग महाशक्ति जातक्षत विनाशिनं रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय नमो नमः ऋक्षवानरवीरौघ प्रसादाय नमो नमः परसैन्यबलाघ्नाय शस्त्रास्त्रघ्नाय ते नमः विषघ्नाय दुषघ्नाय भयघ्नाय नमो नमः महारिपुभयघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राण यन्त्राणां स्तम्भकारिणे पयः पाषाणतरण कारणाय नमो नमः बालार्कमण्डलग्रासकारिणे दुःखहारिणे नखायुधाय भीमाय दन्तायुधधराय च विहङ्गमाय शरवाय वज्रदेहाय ते नमः प्रतिग्रामस्थितायाथ भूतप्रेतवधार्थिने करस्थशैलशस्त्राय रामशस्त्राय ते नमः कौपीनवाससे तुभ्यं रामभक्तिरताय च दक्षिणासाभास्कराय सतां चन्द्रोदयात्मने कृत्याक्षतव्यथाग्नाय शर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम सख्यसञ्जयकारिणे भक्तानां दिव्यवादेषु सङ्ग्रामे जयकारिणे किल्किलावबुबुकाराय घोरशब्दकराय च सर्वाग्निव्याधिसंस्तब्धकारिणे भयहारिणे सदा वनफलाहार सन्तृप्ताय विशेषतः महान् बसिलाबद्ध सेतुबन्धाय ते नमः इत्येतत्कथितं विप्र मारुते कवचं शिवं यस्मै कस्मै न दातव्यं रक्षणीयं प्रयत्नतः अष्टगन्धैर्विलिख्यात कवचं धारयेत्तु यः कण्ठे वा दक्षिणे बाहौ जयस्तस्य पदे पदे किं पुनर्बहुनोक्तेन साधितलक्षदमादरात् प्रजप्तमेतत्कवच असाध्यं चापि साधये ॐ श्रीनारद पुराणोक्तं मारुति कवचं सम्पूर्णम् ॐ हनु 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 हनुमते नमः मारुति नन्दनाय नमः ॐ श्रीमारुति कवचं सनत्कुमार उवाच कार्तवीर्यस्य कवचं कथितं ते मुनीश्वर मोहविध्वंसनं जैत्रं मारुते कवचं शृणु यस्य सन्धारणा सद्यः शरवे नश्यन्ति उपद्रवः भूतप्रेतारिजं दुःखं नाशमेति न संशयः एकदाहं गतो द्रष्टुं रामं रमयतां वरम् आनन्दवनिका संस्थं ध्यायन्तं स्वात्मनः पदं तत्र रामं रमानाथं पूजितं त्रिदशेश्वरैः नमस्कृत्य तदाधिष्ठासनं स्थितवान् पुरः तत्र सर्वे तया भृत्यं रावणस्य वधान्तकं पृष्टं प्रोवाच राजेन्द्रः श्रीरामः स्वयमादरात् कथान्ते भगवान् मारुते कवचं ददौ तमहं ते प्रवक्ष्यामि न प्रकाश्यं कुत्रचित् भविष्यदेतन्निर्दिष्टं बालभावेन नारद श्रीरामेणाञ्जनासूनो भुक्तिमुक्तिप्रदायकं कवच हनुमान् पूर्वतः पातु दक्षिणे पवनात्मजः पातु प्रतीच्यामक्षत्र
सौम्यैषागरतारकम् ऊर्ध्वं पातु कपिश्रेष्ठः केशरी प्रियनन्दनः अधस्ताद् विष्णुभक्तस्तु पातु मध्ये च पावनिः लङ्काभिदाहकः पातु सर्वपदभ्यो निरन्तरम् सुग्रीव सचिवः पातु मस्तकं वायुनन्दनः भालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरं नेत्रे छायापहारी च पातु नः प्लवगेश्वरः कपोलौ कर्णमूले च पातु श्रीराम किङ्करः नासाग्रमञ्जनासूनुः पातु वक्त्रं हरीश्वरः पातु कण्ठं तु दैत्यारिः स्कन्धौ पातु सुरारिजता भुजौ पातु महातेजा करौ चाचरणायुधः नखायुधः पातु उच्छौ पातु कपीश्वरः वक्षो मुद्रापहारी च पातु पार्श्वे भुजायुधः लङ्कानीभूर्जनः पातु पृष्ठदेशे निरन्तराभि श्रीराम भक्तस्तु कटिं पातु नीलात्मजः गुह्यं पातु महाप्राज्ञः शक्तनी अतिथिप्रियः ऊरू च जानुनी पातु लङ्का प्रासादभञ्जनः जघ्रे पातु कपिश्रेष्ठो गुल्फौ पातु महाबलः अचलोद्धारकः पातु पादौ भास्करसन्निभः अङ्गानि पातु सत्त्वाढ्यः पातु पादाङ्गुलीः सदा मुखाङ्गानि महासूरः पातु रोमाणि चात्मवान् दिवारात्रौ त्रिलोकेषु सदा गतिसुतो वतु स्थितं व्रजन्तमासीनं पिबन्तं भक्षतं कपिः लोकोत्तरगुणः श्रीमान् पातु त्र्यम्बकसम्भवः प्रमत्तमप्रमत्तं शयानं गहनेऽम्बुनिः स्थलेऽन्तरिक्षे हाग्नौ पर्वते सागरे द्रुमे सङ्ग्रामे सङ्कटे घोरे विराट रूप धरो बतु डाकनी साकनी मारी कालरात्रि मरीचिका शयानं मां विभूपातु पिशाचोरगराक्षसी दिव्यदेहधरो श्रीमान् सर्वसत्त्वभयङ्करः साधकेन्द्रावनः सस्वत् पातु सर्वत्र एव मां यद्रूपं भीषणं दृष्ट्वा पलायन्ते भयानकाः स सर्वरूपः सर्वज्ञः सृष्टिस्थितकरो वतु स्वयं ब्रह्मा स्वयं विष्णुः साक्षाद्देवो महेश्वरः सूर्यमण्डलगः श्रीदः पातु कालत्रयेऽपि मां यस्य शब्दमुपाकरण दैत्यदानवराक्षसाः देवा मनुष्यास्तिर्यश्च स्थावरा जङ्गमास्तथा सभया भयनिर्मुक्ता भवन्ति स्वकृतानुगाः यस्यानेककथा पुण्यः श्रूयन्ते प्रतिकल्पके सोवताः साधकश्रेष्ठं सदा रामपरायणः वैधातृधातृप्रभृति यत्किञ्चित् दृश्यतेत्यलं विद्धि व्याप्तं यथा कीसरूपेणाञ्जनेन तत् यो विभूषोऽहमेषोऽहं स्वयः स्वयमणुर्बृहद्यजुःसामरूपश्च प्रणवस्त्रीवृतध्वरः तस्मै स्वस्मै च सर्वस्मै नतोऽस्म्यात्मसमाधिना अनेकानन्तब्रह्माण्ड
श्रुते ब्रह्मस्वरूपिणे समारजात्मने तस्मै नतोऽस्यात्मा स्वरूपिणे नमो हनुमते तस्मै नमो मारुतसूनवे नमः श्रीराम भक्ताय श्यामाय महते नमः नमो वानरवीराय सुग्रीव शख्यकारिणे लंका विदहनायाथ महासागरतारिणे सीताशोक विनाशाय राममुद्राधराय च रावणान्तनिदानाय नमः सर्वोत्तरात्मने मेघनाद मखध्वंस कारणाय नमो नमः अशोकवन विध्वंस कारिणे जयदायिने वायुपुत्राय वीराय आकाशोदरगामिने वनपाल शिरक्षेत्रे लंका प्रासाद भंजिने ज्वलत्कांचन वर्णाय दीर्घलांगूलधारिणे सौमित्र जयदात्रे च रामदूताय ते नमः अच्छस्य वधकात्रे च ब्रह्मशस्त्र निवारिणे लक्ष्मणांग महाशक्ति जातक्षत विनाशिनं रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय नमो नमः ऋक्षवानरवीरौघ प्रसादाय नमो नमः परसैन्यबलाघ्नाय शस्त्रास्त्रघ्नाय ते नमः विषघ्नाय दुषघ्नाय भयघ्नाय नमो नमः महारिपुभयघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राण यन्त्राणां स्तम्भकारिणे पयः पाषाणतरण कारणाय नमो नमः बालार्कमण्डलग्रासकारिणे दुःखहारिणे नखायुधाय भीमाय दन्तायुधधराय च विहङ्गमाय शरवाय वज्रदेहाय ते नमः प्रतिग्रामस्थितायाथ भूतप्रेतवधार्थिने करस्थशैलशस्त्राय रामशस्त्राय ते नमः कौपीनवाससे तुभ्यं रामभक्तिरताय च दक्षिणासाभास्कराय सतां चन्द्रोदयात्मने कृत्याक्षतव्यथाग्नाय शर्वक्लेशहराय च स्वाम्याज्ञापार्थ संग्राम सख्यसञ्जयकारिणे भक्तानां दिव्यवादेषु संग्रामे जयकारिणे किल्किलावबुबुकाराय घोरशब्दकराय च सर्वाग्निव्याधिसंस्तब्धकारिणे भयहारिणे सदा वनफलाहार संतृप्ताय विशेषतः महान् बसिलाबद्ध सेतुबन्धाय ते नमः इत्येतत्कथितं विप्र मारुते कवचं शिवं यस्मै कस्मै न दातव्यं रक्षणीयं प्रयत्नतः अष्टगन्धैर्विलिख्याथ कवचं धारयेत्तु यः कण्ठे वा दक्षिणे बाहौ जयस्तस्य पदे पदे किं पुनर्बहुनोक्तेन साधितलक्षदमादरात् प्रजप्तमेतत्कवच असाध्यं चापि साधये ॐ श्रीनारद पुराणोक्तं मारुति कवचं सम्पूर्णम् ॐ हनु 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 हनुमते नमः मारुति नन्दनाय नमः श्रीमारुति कवचं सनत्कुमार उवाच कार्तवीर्यस्य कवचं कथितं ते मुनीश्वर मोहविध्वंसनं जैत्रं मारुते कवचं शृणु यस्य सन्धारणा सद्यः शरवे नश्यन्ति उपद्रवः भूतप्रेतारिजं दुःखं नाशमे
वेति न संशयः एकदाहं गतो द्रष्टुं रामं रमयताम्बरम् आनन्दवनिका संस्थं ध्यायन्तं स्वात्मनः पदम् तत्र रामं रमानाथं पूजितं त्रिदशेश्वरैः नमस्कृत्य तदादिष्टासनं स्थितवान् पुरः तत्र सर्वे तया भृत्यं रावणस्य वधान्तकं पृष्टं प्रोवाच राजेन्द्रः श्रीरामः स्वयमादराः कथान्ते भगवान् मारुते कवचं ददौ तमहं ते प्रवक्ष्यामि न प्रकाश्यं कुत्रचित् भविष्यदेतन्निर्दिष्टं बालभावेन नारद श्रीरामेणाञ्जनासूनो भुक्तिमुक्तिप्रदायकं कवच हनुमान् पूर्वतः पातु दक्षिणे पवनात्मजः पातु प्रतीच्यामक्षक्तः सौम्ये सागरतारकम् ऊर्ध्वं पातु कपिश्रेष्ठः केशरी प्रियनन्दनः अधस्ताद्विष्णुभक्तस्तु पातु मध्ये च पावनिः लङ्काभिदाहकः पातु सर्वपदभ्यो निरन्तरं सुग्रीव सचिवः पातु मस्तकं वायुनन्दनः बालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरं नेत्रे छायापहारी च पातु नः प्लवगेश्वरः कपोलौ कर्णमूले च पातु श्रीराम किङ्करः नासाग्रमञ्जनासूनु पातु वक्त्रं हरीश्वरः पातु कण्ठं तु दैत्यारिः स्कन्धौ पातु सुरारिजतौ भुजौ पातु महातेजा करौ चाचरणायुधः नखायुधः पातु उच्छौ पातु कपीश्वरः वक्षो मुद्रापहारी च पातु पार्श्वे भुजायुधः लङ्कानीभूर्जनः पातु पृष्ठदेशे निरन्तराभि श्रीराम भक्तस्तु कटिं पातु नीलात्मजः गुह्यं पातु महाप्राज्ञ शक्तनी अतिथिप्रियः ऊरू च जानुनी पातु लङ्का प्रासादभञ्जनः जग्घे पातु कपिश्रेष्ठो गुलफौ पातु महाबलः अचलोद्धारकः पातु पादौ भास्करसन्निभः अङ्गानि पातु सत्त्वाढ्यः पातु पादाङ्गुलीः सदा मुखाङ्गानि महासूरः पातु रोमाणि चात्मवान् दिवारात्रौ त्रिलोकेषु सदा गतिसुतो वतु स्थितं व्रजन्तमासीनं पिबन्तं भक्षतं कपिः लोकोत्तरगुणः श्रीमान् पातु त्र्यम्बकसम्भवः प्रमत्तमप्रमत्तं शयानं गहनेऽम्बुनिः स्थलेऽन्तरिक्षे हाग्नौ वा पर्वते सागरे द्रुमे सङ्ग्रामे सङ्कटे घोरे विराट रूप धरो बतु डाकनी साकनी मारी कालरात्रि मरीचिका शयानं मां विभूपातु पिशाचोरगराक्षसी दिव्यदेहधरो श्रीमान् सर्वसत्त्वभयङ्करः साधकेन्द्रावनः सस्व पातु सर्वत्र एव मां यद्रूपं भीषणं दृष्ट्वा पलायन्ते भयानकाः स सर्वरूपः सर्वज्ञः सृष्टिस्थितकरोवतु स्वयं ब्रह्मा स्वयं विष्णु साक्षाद्देवो महेश्वरः सूर्यमण्डलगः श्रीदः पातु कालत्रयेऽपि मां यस्य शब्दमुपाकरण दैत्यदानवराक्षसाः देवा मनुष्यास्तिर्यश्च स्थावरा जङ्गमास्तथा सभया भयनिर्मुक्ता भवन्ति स्वकृतानुगाः यस्यानेककथा पुण्यः श्रूयन्ते प्रतिकल्पके सोवताः साधकश्रेष्ठं सदा रामपरायणः वैधात्रधातृप्रभृति यत्किञ्चित् दृश्यतेत्यलं विद्धि व्याप्तं यथा कीसरूपेणाञ्जनेन तत् यो विभूषो हमे
गणेशोऽहम् स्वयः स्वयमनुर्बृहद्यजुःसामरूपश्च रणवस्त्रीवृतध्वरः तस्मै स्वस्मै च सर्वस्मै नतोऽस्म्यात्मसमाधिना अनेकानन्तब्रह्माण्ड धृते ब्रह्मस्वरूपिणे समारजात्मने तस्मै नतोऽस्यात्मा स्वरूपिणे नमो हनुमते तस्मै नमो मारुतसूनवे नमः श्रीराम भक्ताय श्यामाय महते नमः नमो वानरवीराय सुग्रीव शख्यकारिणे लङ्काविदहनायाथ महासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तनिदानाय नमः सर्वोत्तरात्मने मेघनाद मखध्वंसकारणाय नमो नमः अशोकवनविध्वंसकारिणे जयदायिने वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरक्षेत्रे लङ्का प्रासादभञ्जिने ज्वलत्काञ्चनवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रजयदात्रे च रामदूताय ते नमः अच्छस्य वधकात्रे च ब्रह्मशस्त्रनिवारिणे लक्ष्मणाङ्गमहाशक्ति जातक्षतविनाशिनं रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय नमो नमः ऋक्षवानरवीरौघ प्रसादाय नमो नमः परसैन्यबलाघ्नाय शस्त्रास्त्रघ्नाय ते नमः विषघ्नाय दुषघ्नाय भयघ्नाय नमो नमः महारिपुभयघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः बालार्कमण्डलग्रासकारिणे दुःखहारिणे नखायुधाय भीमाय दन्तायुधधराय च विहङ्गमाय शरवाय वज्रदेहाय ते नमः प्रतिग्रामस्थितायाथ भूतप्रेतवधार्थिने करस्थशैलशस्त्राय रामशस्त्राय ते नमः कौपीनवाससे तुभ्यं रामभक्तिरताय च दक्षिणासाभास्कराय सतां चन्द्रोदयात्मने कृत्याक्षतव्यथाग्नाय शरवक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्राम सख्यसञ्जयकारिणे भक्तानां दिव्यवादेषु सङ्ग्रामे जयकारिणे किल्किलावबूबुकाराय घोरशब्दकराय च सर्वाग्निव्याधिसंस्तब्धकारिणे भयहारिणे सदा वनफलाहार संतृप्ताय विशेषतः महान् बसिलाबद्ध सेतुबन्धाय ते नमः इत्येतत्कथितं विप्र मारुतेः कवचं शिवं यस्मै कस्मै न दातव्यं रक्षणीयं प्रयत्नतः अष्टगन्धैर्विलिख्याथ कवचं धारयेत्तु यः कण्ठे वा दक्षिणे बाहौ जयस्तस्य पदे पदे किं पुनर्बहुनोक्तेन साधितलक्षदमादरात् प्रजप्तमे तत्कवच असाध्यं चापि साधये ॐ श्रीनारदपुराणोक्तं मारुति कवचं सम्पूर्णम् ॐ हनु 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 हनुमते नमः मारुति नन्दनाय नमः।